विष्णुपुराणम् द्वितीयांशः अष्टमोऽध्यायः सूर्यरथ संस्थानादिकथनम् कालस्य निरूपणम् गंगाया उत्पत्तिञ्च। पराशर उवाच व्याख्यातमैतद्ब्रह्मण्ड संस्थानं तव सुव्रत तत प्रमाण संस्थाने सूर्यादीनां शृणुष्व मयि योजनानां सहस्राणि भास्करस्य रथो नव ईशादण्डस्ततैवास्य द्विगुणो मुनिसत्तम सार्धकोटिस्तथा सप्त नियुक्तान्यधिकानि वै योजनानां तु तस्याक्षस्तत्र चक्रं प्रतिष्ठितम् त्रिन्नाभिमते पञ्चारे षण्णे मिन्यत्र यात्मके संवत्सरमये क्रस्त्रम् कालचक्रं प्रतिष्ठितं हयाश्च सप्तचदांसि तेषां नामानि मे शृणु गायत्री च बृहत्युष्णे जगति त्रिष्टुभेव च अनुष्टो पङ्क्तिरित्युक्ता छन्दांसि हरयोरवेः चत्वारिंशत्सहस्राणि द्वितीयोक्षो विवस्वतः पञ्चान्यानि तु सार्धाणि स्यन्दनस्य महामते आक्षप्रमाणमुभयोः प्रमाणं तद्युगार्धयो ह्रस्वोक्षस्तद्युगार्धेन ध्रुवाधारो रथस्य वै द्वितीयेक्षे तु तच्चक्रं सस्थितं मानसाचले मानसोत्तरशैलस्य पूर्वतो वासवीपुरी दक्षिणे तु यमस्यान्या प्रतीच्यां वरुणस्य च उत्तरेण च सोमस्य तासां नामानि मे शृणु वस्वौकसाराशक्रस्य याम्या संयमणि तथा पुरीसुकाजलेशस्य सोमस्य च विभावरी काष्ठां गतो दक्षिणतः क्षिप् शूरिव सर्पति मैत्रेय भगवान् भानोर् ज्योतिषां चक्र संयुतः अहोरात्र व्यवस्थान कारणं भगवान् रविः देवयान परपन्था योगिनां क्लेश संक्षये दिवसस्य वरिर्मध्ये सर्वाकालं व्यवस्थितः सर्वद्वीपेषु मैत्रेय निषार्धस्य च सन्मुखः उदयास्तमाने चैव सर्वकालं तु सम्मुखे विदिशासु त्वशेषासु तथा ब्रह्मन् दिशासु च यैर्यत्र दृश्यते भास्मान् सत्येषामुदयस्मृतः तिरोभावं च यत्रैति तत्रैवास्तमनं रवेः नैवास्तमनमर्कस्य नोदय सर्वदा सतः उदयास्तमनाख्यं हि दर्शनादर्शनं रवेः
शक्रादीनां पुरे तिष्ठन् स्पृशत्येष पुरत्रयम् विकोणौ द्वौ विकोणस्थस्त्रीन् कोणान् द्वे पुरे तथा उदितो वर्धमानाभिर् आमध्यान्नात्तपन् रविः ततःपरं ह्रसन्तिभिर्गोभिरस्तं नियच्छति उदयास्तमनाभ्यां च स्मृते पूर्वा परे दिशो यावत् पुरस्तात्तपति तावत् पृष्ठे च पार्श्वयोः ऋते मर गिरिर्मेरोपरि ब्रह्मण सभा ये मरीचयोर्कस्य प्रयान्ति ब्रह्मण सभा ते निरस्तास्तद्भासा प्रतिपमुपयान्ति वै तस्माद्दिश्युत्तरस्यां वै दिवारात्रे सदैव हि सर्वेषां द्वीपवर्षाणां सेरुरुत्तरतो यतः प्रभाविव स्वतो रात्रावस्तं गच्छति भास्करे विशत्यग्निमतो रात्रो वह्ने द्रूरात् प्रकाशते विशत्यग्निमतो रात्रौ वह्नेर्दूरात् प्रकाशते वह्नो प्रभा तथा भाणोर्दिनेष्वा विशति द्विज अतीव वह्नि संयोगात् अतः सूर्य प्रकाशते तेजसे भास्कराग्नेये प्रकाशोष्णस्वरूपिणी परस्परान् उप्रवेशात् अप्याएते दिवानिशम् दक्षिणोत्तर भूम्यर्ध समुत्तिष्ठति भास्करे अहोरात्रं विशत्यम्भस्तमप्राकाश्य शीलवत् आताम्राही भवत्यापो दिवानक्त प्रवेशनात् दिनं विशति चैवाम्भो भास्करे स्तमोपेयुषी तस्माच्चुक्ल भवन्त्यापो नक्तमह्न प्रवेशनात् एवं पुष्कर मध्येन यदा याति दिवाकरः त्रिंशद्भागस्तो मेदिन्यास्तदा मौहूर्तिकी गतिः कुलालचक्रपर्यन्ते भ्रमन्नेष दिवाकरः करोत्यहस्तता रात्रिं विमुञ्चन्मेदिनीं द्विजः अयनस्योत्तरस्यादौ मकरं याति भास्करः ततः कुम्भं च मीनं च राशे राश्यन्तरं द्विज त्रिष्वेतेष्वथ भुक्तेषु ततो वैषु वतीं गतिं प्रयाति सविता कुर्वन् अहोरात्रं ततः समम् ततो रात्रिः क्षयं याते वर्धते नुदीनं दिनम् ततश्च मिथुनस्यान्ते परां काष्ठामुपागतः राशिं कर्कटकं प्राप्य कुरुते दक्षिणायनम् कुलालचक्रपर्यन्तो यथाशीघ्रं प्रवर्तते दक्षिणप्रक्रमे सूर्यस्तथाशीघ्रं प्रवर्तते अतिवेगितया कालं वायुवेगबलाच्चरन्
तस्मात् प्रकष्टां भूमिं तु काले नाल्पेन गच्छति। सूर्यो द्वादशभिशैग्र्यान् मुहूर्ते दक्षिणायने त्रयोदशार्ध मृक्षाणाम् अह्नातु चरति द्विज। मुहूर्तैस्तावद्रुक्षाणि नक्तमष्टादशैश्चरन् कुलालचक्र मध्यस्थो यथा मन्दं प्रसर्पति। यतोदगयने सूर्यः सर्पते मन्दविक्रमः। तस्माद्दीर्घेण कालेन भूमिमल्पां तु गच्छति। अष्टादश सुहूर्तं यत् उत्तरायन पश्चिमम् अहर् भवति तच्चापि चरते मन्दविक्रमः। त्रयोदशार्धमह्नातु वृक्षाणां चरते रविः। मुहूर्तैस्तावद्रुक्षाणि रात्रौ द्वादशभिश्चरन् अतो मन्दतरं नाभ्यां चक्रं भ्रमति वै यथा मृत्पिण्ड इव मध्यस्थो ध्रुवो भ्रमति वै तथा। कुलालचक्रनाभिस्तु यथा तत्रैव वर्तते। ध्रुवस्तता हि मैत्रेय तत्रैव परिवर्तते। उभयो काष्ठयोर्मध्ये भ्रमतो मण्डलानि तु दिवानक्तं च सूर्यस्य मन्दाशीघ्रा च वै गतिः। मन्दाह्नी यस्मिन्नयने शीघ्रानक्तं तदा गतिः। शीघ्रानिशि यदा चास्य तदा मन्दा दिवा गतिः। एकप्रमाणमेवैष मार्गं याति दिवाकरः। अहोरात्रेण यो भुङ्क्ते समस्ताराशयो द्विज। षडेव राशीन् यो भुङ्क्ते रात्रावन्यांश्च षड्दिवा। राशिप्रमाणजनिता दीर्घह्रस्वात्मता दिने तथा निशायां राशीनां प्रमाणैर्लघुदीर्घता। दिनादेर्दीर्घह्रस्वत्वं तद्भोगे नैव जायते। उत्तरे प्रक्रमे शीघ्रा निशि मन्दा गतिर्दिवा। दक्षिणे त्वयने चैव विपरीतां विवस्वतः। उषारात्री समाख्याता व्युष्टिश्चाप्युच्यते दिनं। प्रोच्यते च तथा सन्ध्या उषाव्युष्ट्योर्यदन्तरम्। सन्ध्याकाले च सम्प्राप्ते रौद्रे परमदारुणे मन्देहा राक्षसघोराः सूर्यमिच्छन्ति खादितुम्। प्रजापतिकृतशापस्तेषां मैत्रेय राक्षसाम्। अक्षयत्वं शरीराणां मरणं च दिने दिने। ततः सूर्यस्य तैर्युद्धं भवत्यत्यन्तदारुणम्। ततो द्विजोत्तमास्तोयं संक्षिपन्ति महामुने। ओंकार ब्रह्म संयुक्तं गायत्र्या चाभिमन्त्रितं। तेन दह्यन्ति ते पापा वज्रीभूतेन वारिणा।
अग्निहोत्रे हूयते या समंत्रा प्रतमाहुतिः सूर्यो ज्योतिस्सहस्रांशो समादीप्यति भास्करः सूर्यो ज्योतिस्सहस्रांशो समादीप्यति भास्करः ओंकारो भगवान् विष्णुस्त्रिधामावच सांपतिः तदुच्चारणतस्ते तो विनाश यान्ति राक्षसाः वैष्णवोंश परसूर्यो योऽन्तर्ज्योतिरसंप्लवम् अभियायक ओंकारस्तस्य तत्प्रेरकं परम् तेन संप्रेरितं ज्योतिरोंकारेणात् दीप्तिमत् दहत्यशेष रक्षांसि मन्देहाख्यान्य घाणि वै तस्मान्नो लंघनं कार्यं संध्योपासनकर्मणः सहन्ति सूर्यं संध्याया नोपास्तिं कुरोते तु यः तत प्रयाति भगवान् ब्राह्मणैरभिरक्षितः वालकिल्यादिभिश्चैव जगत् पालनोदयतः वालकिल्यादिभिश्चैव जगत् पालनोद्यतः काष्ठानिमेषा दश पञ्च चैव त्रिंशच्च काष्ठा गणयेत् कलां च त्रिंशत् कलश्चैव भवेन्मुहूर्तस्तैस्त्रिंशत् आरात्र्यहणि समेते ह्रास्वृद्धि त्वहर्भागोर्दिवसानां यथाक्रमं सन्ध्यामुहूर्तमात्रा वै ह्रासवृद्धौ समास्मृता रेखा प्रभृत्यथादित्ये त्रिमुहूर्तगतेरवो प्रातस्मृतस्ततः कालो भागश्चाह्नस पञ्चमः तस्मात् प्रातस्तनात् कालात् त्रमुहूर्तस्तु संगवः मध्याह्नस्त्रिमुहूर्तस्तु तस्मात् कालात्तु संगवात् तस्मान् माध्याह्निकात् कालात् अपराह्न इति स्मृतः त्रय एव मुहूर्तास्तु कालभागस्मृतो बुधैः अपराह्ने व्यतीते तु कालसायाह्न एव च दश पञ्च मुहूर्तं वै मुहूर्तास्त्रय एव च दश पञ्च मुहूर्तं वै अहर्वैषुवतं स्मृतम् वर्धते ह्रसेत चैवाप्ययने दक्षिणोत्तरे अहस्तु ग्रसते रात्रिं रात्रिर्ग्रसति वासरम् शरद्वसन्तयोर्मध्ये विषुवं तु विभाव्यते तुलामेष गते भानो समरात्रिदिनं तु तत् कर्कटावस्थिते भानो दक्षिणायनमुच्यते उत्तरायनमप्युक्तं मकरस्ते दिवाकरे त्रिंशन्मुहूर्तं कथितम् अहोरात्रं तु यन्मया तानि पञ्चदश ब्रह्मन् पक्ष इत्यभिधीयते मासपक्षद्वयेनोक्तो द्वौ मासो चार्कजावृतुः ऋतुत्रयं चाप्ययनं द्वेयने वर्षसंज्ञिते संवत्सरादय पञ्च चतुर्मासविकल्पिताः
निश्चय सर्वकालस्य युगमित्यभिधीयते संवत्सरस्तु प्रथमो द्वितीय परिवत्सरः इद्वत्सरस्तृतीयस्तु चतुर्थश्चानुवत्सरः वत्सर पञ्चमश्चात्र कालोयं युगसञ्जितः यश्वेतस्योत्तरशैलः शृङ्गवाणिति विश्रुतः त्रीणि तस्य तु शृङ्गाणि मैरयं शृङ्गवान् स्मृतः दक्षिणं चोत्तरं चैव मध्यं वैषुवतं तथा शरद्वसन्तयोर्मध्ये तद्भानो प्रतिपद्यते मेषादौ च तुलादौ च मैत्रेय विषुवं स्मृतम् तदा तुल्यमहोरात्रं करोति तिमिरापहः दश पञ्च मुहूर्तं वै तदेतदुभयं स्मृतम् प्रथमे कृत्तिकाभागे यदा भास्वांस्तदा शशी विशाखानां चतुर्थे श्वे मुने तिष्ठत्य संशयम् विशाखानां यदा सूर्यश्चरत्यंशं तृतीयकम् तदा चन्द्रं विजानीयात् कृत्तिका शिरसि स्थितिं तदा चन्द्रं विजानीयात् कृत्तिका शिरसि स्थितम् तदैव विशुवाक्योऽयं कालपुण्योऽभिधीयते तदा दानादिदेयाणि देवेभ्य प्रयतात्मभिः ब्रह्मणेभ्य पितृभ्यश्च मुखमेतत्तु दानाजम् दत्तदानस्तु विशुवे कृतकृत्योऽभिजायते अहोरात्रार्धमासा तु कलाकाष्ठाक्षणस्तथा पौर्णमासी तथा ज्ञेया अमावास्या तथैव च सिनीवालिकुहुश्चैव एका चानुमतिस्तथा तपस्तपस्यै मधुमाधवौ च शुक्रशुचिश्चायनमुत्तरं स्यात् नभो नभस्यौ च इषस्ततोर्जः सहस्रस्याविति दक्षिणं तत् लोकालोकश्च यः शैलः प्रागुक्तो भवतो मया लोकपालास्तु चत्वारस्तत्र तिष्ठन्ति सुव्रताः सुधामा शङ्कपाच्चैव कर्दमस्यात्मजौ द्विज हिरण्यरोमा चैवान्यश्चतुर्थकेकुमानपि निर्धन्द्वा निरभीमाना निरस्तन्द्रा निष्परिग्रहाः लोकपाला स्थिता ह्येते लोकालोके चतुर्दिशम् उत्तरं पदगस्त्यस्य अजवीत्याश्च दक्षिणं पितृयाणस वैपन्था वैश्वानरपताद् बहिः तत्रासते महात्मान ऋषयो अग्निहोत्रिणः भूतारम्भकृतं ब्रह्म शंसन्तो ऋत्विगुद्यथाः प्रारभन्ते तु ये लोकास्तेषां पन्थास दक्षिणः चलितं ते पुनर्ब्रह्म स्थापयन्ति युगे युगे सन्तत्या तपसा चैव
मर्यादाभिश्रुतेन च जायमानास्तु पूर्वे च पश्चिमानां गृहेषु वै पश्चिमाश्चैव पूर्वेषां जायन्ते विधनेष्विह एवमावर्तमानास्ते तिष्ठन्ति नियतव्रताः सवितुर्दक्षिणं मार्गं श्रिता ह्यचन्द्रतारकम् नागावीत्युत्तरं यच्च सप्तर्षेभ्यश्च दक्षिणम् उत्तरसवितुपन्था देवयानश्च सस्मृतः तत्र ते वासिनः सिद्धा विमला ब्रह्मचारिणः सन्ततिं ते जुगुप्सन्ति तस्मान्मृत्युर्जितश्च तैः अष्टाशीतिसहस्राणि मुनीनाम् ऊर्ध्वरेतसाम् उदक्पन्तनमर्यम्नः स्थिता ह्यभूतसम्प्लवम् ते से प्रयोगा लोभस्य मैथुनस्य च वर्जनात् इच्छाद्वेषप्रवृत्ति च भूतारम्भविवर्जनात् पुनश्च कामासंयोगाच्छब्दादेर्देशदर्शनात् इत्येभिः कारणैः शुद्धास्ते मृतत्वं हि भेजिरे आभूतसम्प्लवं स्थानम् अमृतत्वं विभाव्यते त्रैलोक्यस्थितिकालोऽयम् अपुनर्मार उच्यते ब्रह्महत्याश्वमेधाभ्यां पापपुण्यकृतो विधिः आभूतसम्प्लवान्तन्तो फलमुक्तं तयोर्द्विज यावन्मात्रे प्रदेशे तु मैत्रेयावस्थितो ध्रुवः क्षयमायाति तावत्तो भूमेराभूतसम्प्लवात् ऊर्ध्वोत्तरमृषिभ्यस्तु ध्रुवो यत्र व्यवस्थितः एतद्विष्णुपदं दिव्यं तृतीयं व्योम्नि भासुरं निर्धूतदोषपङ्कानां यतीनां संयतात्मनां स्थानं तत्परमं विप्र पुण्यपापपरीक्षये अपुण्यपुण्यो परमे क्षीणाशेषप्तिहेतवः अपुण्यपुण्यो परमे क्षीणाशेषाप्तिहेतवः यत्र गत्वा न शोचन्ति तद्विष्णो परमं पदम् धर्मध्रुवात्यास्तिष्ठन्ति यत्र ते लोकसाक्षिणः तत्साष्टयोत्पन्नयोगर्धिस्तद्विष्णोपरम्पदम् यत्रोतम् एतत्प्रोतं च यद्भूतं स चराचरम् भव्यं च विश्वं मैत्रेय तद्विष्णो परमं पदम् दिविव चक्षुरातन्तं योगिनां तन्मयात्मनां दिविव चक्षुरातत्तं योगिनां तन्मयात्मनां विवेकज्ञानदृष्टं च तद्विष्णो परमं पदम् यस्मिन् प्रतिष्ठितो भास्वान् मेढीभूत स्वयं ध्रुवः ध्रुवे च सर्वज्योतींषे ज्योतिष्वम्भो मुचो द्विज मेघेषु सङ्गता वृष्टिर्वृष्टे सृष्टिश्च पोषणम् आप्यायनं च सर्वेषां देवादीनां महामुने ततश्च
चाज्याहुति द्वारा पोषितास्ते हविर्भुजः वृष्टे कारणतां यान्ति भूतानां स्थितये पुनः एवमेतत् पदं विष्णोः तृतीयम् अमलात्मकम् आधारभूतं लोकानां त्रयाणां वृष्टिकारणम् तत प्रभवति ब्रह्मन् सर्वपापहरासरेत् गंगादेवांगनांगानां अनुलेपनपिञ्जरा वामपादाम्बुजांगुष्टन् अखस्त्रोत्तो विनिर्गतां विष्णोर्विभार्तीयां भक्त्या शिरसाहर्निशं ध्रुवः ततः सप्तर्षयो यस्याः प्राणायामपरायणाः तिष्ठन्ति वीचिमालाभिर्ओह्यमानजटाजले वार्योधये सन्ततैर्यस्याः प्लावितं शशिमण्डलं भूयोदीकतरां कान्तिं वहत्येदत् दुःखक्षये मेरुपृष्ठे पतत्युच्चैर्निष्क्रान्ता शशिमण्डलात् जगत् पावनार्थाय प्रयाति च चतुर्दिशम् सीतिचालकनन्दा च चक्षुर्भद्रा च संस्थिता एकैव या चतुर्भेदा दिग्भेदगतिलक्षणा भेदं चालकनन्दाख्यं यस्या सर्वोऽपि दक्षिणां दधार शिरसा प्रीत्य वर्षाणामधिकं शतम् शम्भोर्जटाकलापाच्च विनिष्क्रान्तास्थिशर्कराः प्लावयित्वा दिवं निन्ये या पापान् सगरात्मजान् स्त्रातस्य सलीले यस्याः सद्यपापं प्रणश्यति अपूर्वपुण्यप्राप्तिश्च सद्यो मैत्रेय जायते दत्ता पितृभ्यो यत्रापस्तनये श्रद्धयान्वितैः समाशतं प्रयच्छन्ति तृप्तिं मैत्रेय दुर्लभाम् यस्यामिष्ट्वा महायज्ञैर्यज्ञेशं पुरुषोत्तमम् द्विजभूपा परां सिद्धिम् अवापुर्दिवि चेह च स्नानाद्विधूतपापाश्च यज्जलैर्यतयस्तथा केशवासक्तमनसः प्राप्तनिर्वाणमुत्तमम् श्रुताभिलषिता दृष्टा स्पृष्टा पीतावगाहिता या पावयति भूतानि कीर्तिता च दिवे दिने गगागङ्गेति यैर्नाम योजनाना शतश्वपि स्थितैरुच्चारितं हन्ति पापं जन्मत्रयार्जितम् यथा सा पावनायालं त्रयाणां जगतामपि समुद्भूता परं तत्तु तृतीयं भगवत्पदम् समुद्भूता परं तत्तु तृतीयं भगवत्पदम् इति श्रीविष्णुपुराणे द्वितीयांशे अष्टमोऽध्यायः।